गिरिशन्तहस्ते बिभ्रश्यस्तवे शिवाङ्गिरित्रताङ्गुरुमाहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिचाश्चावधामसि यथा नः सर्वमिज्जगति यक्ष्मगुं समना असत् अध्यवोचदधिभक्ताः प्रथमो दिव्योऽभिषक् अहेगश्च सर्वा अङ्गम्भन् सर्वा अस्तु या तधान्यः असभ्यस्ताम्रो अरुणवतव भृस्समङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रिता सहस्रशो वैशाखं हेडयीमहे असभ्यो वसर्पतनीलग्रीवो विलोहितः उतैनं गोपा अदशन् अदहात्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्युभयोरात्मयोज्यां याश्च ते अस्ति शवः पराता भगवो वप अवतत्त्वधनुस्वगं सहस्राक्षसते निशीर्यशल्याणां मुखा शिवो नः सुमना भव वेद्यं दनः कपर्ध्यनो विशल्यो बाणभागम् उत अनेशन्नस्येषव आभरस्य निषङ्गदहि या ते हेतर्मेडिष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतक्ष्मयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानाय तथाय तृष्णवे उभाभ्यामतते नमो बाहुभ्यां तव तन्मने।